भवती किमर्थं संस्कृतम् इच्छति? अहम् अतएव संस्कृतम् इच्छामि, यतोहि जनाः जानन्ति संस्कृतं सर्वासां भाषाणां जननी अस्ति। तु एकं तु भाषा संस्कृतं सर्वासां भाषाणां जननी अस्ति, अहमपि जननी अस्मि। तर्हि एका यदि जननी माता यदि संस्कृतं पठति तर्हि सम्पूर्णगृहम् एव संस्कृतमयं भवति। तु संस्कृतेन संस्कृतिनिर्माणं भवति, अस्माकं संस्कृतिनिर्माणं भवति, तेन अस्माकं राष्ट्रस्य अपि उन्नतिः भवति, विकासः भवति। अतः अहं संस्कृतम् इच्छामि। तर्हि आगस्ट् 9th 10th मध्ये संस्कृतमेला इति एकं संस्कृतवैभवं कार्यं निर्मितम् अस्ति। सो तत्र मूलविषयं किं संस्कृतवैभवम् इत्युक्ते? संस्कृतवैभवम् अस्माकं तत्र प्रयोजनम् अस्ति, अभिप्रायः अस्ति यत् संस्कृतं जनाः चिन्तयन्ति संस्कृतं बहु कठिनम् अस्ति, संस्कृतम् एकवर्गीयजनानां भाषा अस्ति इत्युक्ते पण्डितजनानां, तद् मिथ्या, तस्याः धारणायाः मिथ्याधारणायाः दूरीकरणं कर्तुं वयम् एतस्य कार्यक्रमस्य आयोजनं कुर्मः। अन्यत् संस्कृतवैभवं यथा नाम्ना एव ज्ञायते यत् किमस्ति संस्कृतमध्ये, किं वैभवम् अस्ति इत्युक्ते विज्ञानं कथमस्ति संस्कृतमध्ये, अन्यत् लोक सामान्यजनानां कृते संस्कृतं कथम् उपयोगी अस्ति, तद् वयं प्रदर्शयितुम् एतादृशं कार्यक्रमं कुर्मः। तत्र के आगन्तुं शक्नोति, वृद्धाः वा अथवा बालकाः वा, के आगच्छन्ति? तत्र ये केऽपि जनाः सन्ति येषां मनसि संस्कृतं प्रति अनुरागः अस्ति, संस्कृतं प्रति रुचिः अस्ति, ते सर्वे आगन्तुं शक्नुवन्ति। 8 वर्षतः 80 वर्षीयपर्यन्तं कोऽपि आगन्तुं शक्नोति। उत्तमं, धन्यवादः। जयतु जयतु संस्कृतभाषा, जयतु जयतु संस्कृतभाषा, वसतु वदने संस्कृतभाषा, वसतु वदने संस्कृतभाषा, अस्माकं भाषा संस्कृतभाषा, अस्माकं भाषा संस्कृतभाषा।